वराह पुराणम सप्ताशीत्यधिकशततमोऽध्यायः अत सृष्टिपितृयज्ञो सर्गोत्पत्तिः देवादीनामुत्पत्तिः पुत्रशोकसन्तप्स्य निमेर्नारदेन ज्ञानोपदेशतः समाश्वासनम् तच्चिन्तनेनागतेन स्ववंशकर्त्रात्रेयेणोपदिष्ट पितृयज्ञ मृतस्योत्तरक्रिया सुतवाच एवं नारायणाच्छ्रुत्वा सामही संशीतव्रता कराभ्यामञ्जलिं कृत्वा माधवं पुनरब्रवीत् धरण्युवाच श्रुतमेतन्मयाख्यानं क्षेत्रस्य च महत्फलम् एकं मे परमं गुह्यं तद्भवान् वक्तुमर्हति पितृयज्ञस्य माहात्म्यं सोमदत्तो नराधिपः मृगयां समुपागम्य यत्त्वया पूर्वभाषितम् को गुणपितृयज्ञस्य कथमेव प्रयुज्यते केन चोत्पादितं श्राद्धं कस्मिन्नर्थे किमात्मकम् एतदिच्छाम्यहं श्रोतुं विस्तरेण वदस्व मे श्रीवराह उवाच साधु भूमे महाभागे यन्मां त्वं परिपृच्छसि मोहितासि वरारोहे भाराक्रांता वसुंधरे दिव्यां ददामि ते बुद्धिं शृणु सुंदरे तत्त्वतः कथयिष्यामि ते ह्येवं श्राद्धोत्पत्ति विनिश्चयम् आदौ स्वर्गस्य चोत्पत्तिं देवानां च वरानने निष्प्रभेऽस्मिन् निरालोके सर्वतस्तमसावृते स्रष्टुं वै बुद्धिरुत्पन्ना त्रैलोक्यं सचराचरम् सोऽहं च शेषपर्यङ्के एकश्चैव पराङ्मुखः स्वभामि च वरारोहे अनन्तशयने ह्यहम् निद्रामायामयीं कृत्वा जागर्मि च स्वभामि वा विष्णुमायामयं कृत्वा जानासि त्वं न धारिणी युगं युगसहस्राणि यास्यन्ति च गतानि च न त्वं मम विजानासि ज्ञातुं मायां यशस्विनी धारितं मम सुश्रोणि दिवा पञ्चशतानि च वाराहं रूपमादाय न जानासि हि भामिनी यन्मां पृच्छसि वैज्ञातुम् आत्मानं च यशस्विनी एकमूर्तिस्त्रिधा जातो ब्रह्मविष्णोहरात्मकः क्रोधहेतोर्मया सृष्ट ईश्वरोऽसुरनाशनः मम नाभ्यामभूत् पद्मं पद्मगर्भपितामहः एवं त्रयो वयं देवाः कृत्वा हे कारणवां महीं तिष्ठाम परमप्रीत्या मायां कृत्वा तु वैष्णवीं सर्वं तज्जलपूर्णं तु न चाज्ञायत किञ्चन पटमेकं वर्जयित्वा विष्णुमूलं यशोद्रुमम्
तिष्ठाम वट वृक्षेहम मायया बाल रूपद्रक पश्यामि च जगत् सर्वं त्रैलोक्यं यन्मया कृतम् वारयामि वरारोहे ध्यानासि त्वं धरे शुभे कालेन तु तदा देवी कृत्वा वै वडवामुखम् विनिसृतं जलं तत्र मायया तदनन्तरम् प्रलये च विनिर्वृत्ते ब्रह्मालोकपितामहः मुहूर्तं ध्यानमस्थाय भाषितो वचनं मया शीघ्रमुत्पादय ब्रह्मन् देवतासुरमानुषान् एवमुक्तो मया देवी गृह्यत्तत्र कमण्डलम् उपस्पृश्य शुचिर्भूत्वा ब्रह्मा चोत्पादयन् सुरान् आदित्या वसवो रुद्रा अश्विनौ च मरुद्गणाः तारणार्थं च सर्वेषां ब्रह्मणान् भुवि दैवतान् बाहुभ्यां क्षत्रमुत्पन्नं वैश्याहूरु विनिसृताः पद्भ्यां विनिसृता शूद्राः सर्ववर्णोपचारकाः देवताश्चासुरा देवी जातास्ते ब्रह्मणस्तथा देवता ह्यसुरा सर्वे तपो वीर्य बलान्विताः आदित्या वसवो रुद्रा अश्विनौ च मरुद्गणाः देवतास्तु त्रयस्त्रिंशत् अदित्यां जनयन् पुरा दित्यां च जनिता पुत्रा असुरासुरशत्रवः प्रजापतिश्चाजनय धृषींश्चैव तपोधनान् तेजसा भास्कराकाराः सर्वे शास्त्रविधो द्विजाः तेषां पुत्राश्च पौत्राश्च जनिता ब्रह्मसूनुना निमेस्तो वंशसम्भूतो आत्रेय इति विश्रुतः जातमात्रो महात्मा स श्रीमांश्चापि तपोनिधिः एकचित्तं समाधाय तपश्चरति निश्चलः पञ्चाग्निर्वायुभक्षश्च एकपादोर्ध्वबाहुकः शीर्णपर्णाम्बुभक्षश्च शिशिरे च जलेशयः सकृच्छ्रे फलभक्षश्च पुनश्चान्द्रायणं चरन् वर्षाणां च सहस्राणि तपस्तप्त्वा वसुन्धरे मृत्युकाल मनुप्राप्तस्तत पञ्चत्वमागतः नष्टं च तं सुतं दृष्ट्वा निमेषोक उपाविशत् पुत्रशोकाभिसंयुक्तो दिवारात्रौ च चिन्तयन् निमिकृत्वा ततः शोकं विधानात् तत्र माधवी तं मनोगत संकल्पं त्रिरात्रे प्रत्यपद्यत तस्य प्रतिविशुद्धस्य माघमासे तु द्वादशी मानसं सृज्य विषयं बुद्धिर्विस्तारगामिनी सन्निमेश्चिन्तयामास श्राद्धकल्पं समाहितः यानि तस्यैव भोज्यानि मूलानि च फलानि च यानि कानि च भक्ष्याणि नवश्च रससम्भवः यानि तस्यैव चेष्टानि सर्वमेतत् उदाहरेत्
आमन्त्र्य ब्राह्मणं पूर्वं शुचिर्भूत्वा समाहितः दक्षिणावर्ततः सर्वं अकरोद्दृशे सत्तमः सप्तकृत्वस्ततस्तत्र युगपत्समुपाविशत् दत्त्वा तु मांसशाकानि मूलानि च फलानि च पूजयित्वा तु विप्रान् स सप्तकृत्वश्च सुन्दरी कृत्वा तु दक्षिणाग्रांश्च कुशांश्च प्रयतः शुचिः प्रदधौ श्रीमते पिण्डं नाम गोत्रमुदाहरन् तत्कृत्वा स मुनिश्रेष्ठो धर्मसङ्कल्पमात्मनः एवं दिने गते भद्रे ह्यस्तं प्राप्ते दिवाकरे ब्रह्मकर्मोत्तमं दिव्यं भावसाध्यमुपासत एकाकी यत चित्तात्मा निराशी निष्परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्चं नातिनीचं च चेलाजिन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत चित्तो जितेन्द्रियः उपविश्यासने युञ्जद्योगमात्मविशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थितः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रकाशात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः संयम्य मयि चित्तं यो युक्त आसीत् मत्परः प्रयुञ्जीत तदात्मानं मद्भक्तो नान्यमानसः एवं निर्वृत्त सन्ध्यायां ततो रात्रिरुपागता पुनश्चिन्तितुमारब्धः शोकसंविघ्नमानसः कृत्वा तु पिण्डसङ्कल्पं पश्चात्तापं चकारः अकृतं मुनिभिः सर्वं किं मया तदनुष्ठितम् निवापकर्म ह्यशुचे पुत्रार्थे विनियोजितम् अहो स्नेहप्रभावेण मया चाकृतबुद्धिना कथं ते मुनयशापात् प्रदहेयुर्न मामिति सदेवासुरगन्धर्व पिशाचोरगराक्षसाः किं वक्ष्यन्ति च मां सर्वे एवै पितृपदे स्थिताः एवं विचिन्त्यमानस्य गता रात्रिर्वसुन्धरे पूर्वसन्ध्यानो सम्प्राप्ता उदिते च दिवाकरे सन्ध्याविधिं विनिर्वर्त्य हुत्वाग्नीं विजसत्तमः सन्ध्याविधिं विनिर्वर्त्य हुत्वाग्नीं विजसत्तमः पुनश्चिन्तां प्रपन्नः आत्रेयो ह्यति दुःखितः एकाकी भाषते तत्र शोकपीडितमानसः दिग्वयो दिक्च मे कर्म दिग्बलं दिक्च जीवितं पुत्रं सर्वसुखैर्युक्तं जीवितं हीन दृश्यते नरकं भूतिकाख्यातं हृदि दुःखं विदुर्बुधाः परित्राणं ततः पुत्राद् इच्छन्तीह परत्र च पूजयित्वा तु देवांश्च दत्त्वा दानं त्वनेकशः हुत्वाग्निं विधिवच्चैव स्वर्गं तु लभते नरः
पुत्रेण लभते येन पौत्रेण च पितामहः अथ पुत्रस्य पौत्रेण मोदन्ते प्रपितामहः पुत्रेण श्रीमता हीनं नाहं जीवितुमुत्सहे एतस्मिन्नन्तरे देवी नारदो द्विजसत्तमः जगाम तापसारण्यं ऋष्याश्रम विभूषितं सर्वकामयुतं रम्यं बहुपुष्पफलोदकं तत्प्रवेश्याश्रमपदं भ्राजमानं स्वतेजसा तं दृष्ट्वा पूजयामास स्वगतेनाथ धर्मवेत् तस्मै दत्त्वा पाद्यमर्घ्यम् आसने चोपवेश्य च उपविश्यासने देवी नारदो वाक्यमब्रवीत् नारद उवाच निमे शृणो महाप्राज्ञ शोकमुत्सृज्य दूरतः अशौचानन्वशोचस्वम् अशोचानन्वशोचस्त्वं प्रज्ञावान्नावबुध्यसे गतासून गतासूंश्च नानुशोचन्ति पण्डिताः मृतं वा यदि वा नष्टं यो यान्तमनुशोचति अमित्रात्तस्य हृष्यन्ते सच्चापि न निवर्त तते अमरत्वं न पश्यामि त्रैलोक्ये सचराचरे देवता सुर गंधर्वा मानुषा मृग पक्षिणः सर्वे काल वशं यान्ते सर्वे काल मुदीक्षते जातस्य सर्वभूतस्य कालो मृत्युरुपस्थितः अवश्यं चैव गन्तव्यं कृतांत विहितेन च तव पुत्रो महात्मा वै श्रीमान् नाम श्रियो निधिः पूर्णं वर्षसहस्रं तो तप कृत्वा सुदुश्चरम् मृत्युकालमनुप्राप्य गतो दिव्यां परां गतिम् एतत् सर्वं विदित्वा तु नानुशोचितुमर्हति नारदे नैव मुक्ते तु श्रुत्वा स द्विजसत्तमः प्रणम्य शिरसा पादौ निमिरुद्विघ्नमानसः भीतो गदगदया वाचा निःश्वसंश्च मुहुर्मुहुः सव्रीडो भाषते विप्रः कारुण्येन समन्वितः अहो मुनिवरश्रेष्ठ अहो धर्म विदाम्बर सान्त्वितोऽस्मि त्वया विप्र वचनैर्मधुराक्षरैः प्रणयात् सौहृदाद्वापि स्नेहात् वक्ष्यामि तच्छृणु शोको निरन्तरं चित्ते ममैतद्धृदि वर्तते कृतस्नेहस्य पुत्रार्थे मया संकल्प्य यत्कृतं तर्पयित्वा द्विजान् सप्त अन्नाद्येन फलेन च पश्चाद्विसर्जितं पिण्डं दर्भानास्तीर्य भूतले उदकानयनं चैव ह्यपसव्येन वासितम् शोकस्य तु प्रभावेण एतत् कर्म मया कृतम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरणं द्विज नष्टबुद्धिस्मृतिस्सत्त्वो ह्यज्ञानेन विमोहितः न च श्रुतं मया पूर्वं न देवैर्ऋषिभिः कृतम् मयं तीव्रं प्रपश्यामि मुनिशापात् सुदारुणात् नारद उवाच
न भेतव्यं द्विजश्रेष्ठ पितरं शरणं व्रज अधर्मं न च पश्यामि धर्मो नैवात्र संशयः नारदेनैव मुक्तस्तो निमिर्ध्यानमुपाविशत् कर्मणा मनसा वाचा पितरं शरणं गतः ततोति चिन्तयामास वंशकर्तारमात्मनः ध्यायमानस्ततोऽप्याशु आजगाम तपोधनम् पुत्रशोकेन संतप्तं पुत्रं दृष्ट्वा तपोधनम् पुत्रमाश्वासयामास वाग्भिरिष्ठाभिरव्ययैः निमे संकल्पितस्तेयं पितृयज्ञस्तपोधन पितृयज्ञेति निर्दिष्टा धर्मोऽयं ब्रह्मणा स्वयं ततो ह्यतितरो धर्मः क्रतुरेक प्रतिष्ठितः कृतस्वयं भुवा पूर्वं श्राद्धं यो वित्तमः शृण्वतो नारदस्यापि विधिं विधिविदाम्बरः श्राद्धकर्म विधिं चैव प्रेतकर्म च या क्रिया श्रोषुः सुन्दरित्वेन यथा दाता स पुत्रकः मम चैव प्रसादेन तस्य बुद्धिं ददाम्यहम् जातस्य सर्वभूतस्य कालमृत्युरुपस्थितः अवश्यमेव गन्तव्यं धर्मराजस्य शासनात् अमरत्वं न पश्यामि पिपीलादीनि जन्तवः जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च मोक्षकर्म विशेषेण प्रायश्चित्तेन च ध्रुवम् सत्त्वं रजस्तमश्चैव त्रयशारी रजा स्मृताः अल्पायुषो नरा पश्चाद् भविष्यन्ति युगक्षये सात्विकं नावबुध्यन्ते कर्मदोषेन तामसः तामसं नरकं विन्द्यात्तिर्यज्ञोणिं च राक्षसीं सात्विकं मुक्तियानाय यान्ति वेदविदो जनाः धर्मज्ञानं तथैश्वर्यं वैराग्यमिति सात्विकं क्रोरोभीरोर्विषादिच्च हिंसको निरपत्रपः अज्ञानान् दश्च पैशाचम् एतेषां तामसा गुणाः तामसं तद्विजानीयात् उच्यमानो न बुध्यति दुर्मदो श्रद्धधानश्च विज्ञेयास्तामसा नराः प्रबलो वाचियुक्तश्चाच चलबुद्धिः सदा यतः शूरः सर्वेषु व्यक्तात्मा विज्ञेया राजसा नराः शान्तो दान्तो विशुद्धात्मा विज्ञेय श्रद्धयान्वितः तपःस्वाध्यायशीलश्च एतेषां सात्विका गुणाः एवं सञ्चिन्तयानस्तु न शोकं कर्तुमर्हसि त्यज शोकं महाभाग शोकः सर्वविनाशनः शोको दहति गात्राणि बुद्धिशोकेन नश्यति लज्जा धृतिश्च धर्मश्च श्रीकीर्तिश्च स्मृतिर्नयः त्यजन्ति सर्वधर्मश्च शोकेनोपहतं नरम् एवं शोकं त्यजित्वा तु निःशोको भव पुत्रक
मूढ़स्नेह प्रभावेण कृत्वा हिंसान् ब्रूते तथा पच्यते नरके घोरे ह्यात्मदोषैर्वसुन्धरे स्नेहं सर्वेषु संयम्य बुद्धिं धर्मे नियोजयेत् धर्मलोके हितार्थाय शृणु सत्यं ब्रवीम्यहम् चातुर्वर्णस्य वक्ष्यामि यश्च स्वायम्भुवो ब्रवीत् नेमि प्रभृतिनामेवं येन श्राद्धं प्रवर्तते कंठस्थानं गते जीवे भीतिविभ्रान्तमानसः ज्ञात्वा च विह्वलं तत्र शीघ्रं निस्सारयेद् गृहात् कुशास्तरा न शायी च दिश सर्वा न पश्यति लब्ध स्मृतिर् मुहूर्तं तु यावज्जीवो न पश्यति वाचये स्नेह भावेन भूमि देवा द्विजातयः सुवर्णं च हिरण्यं च यतोत्पन्नेन माधवी परलोक हितार्थाय गोप्रदानं विशेष्यते सर्वदेव मया गाव ईश्वरेणावतारिताः अमृतं क्षरयन्त्यश्च प्रचरन्ति महीतले एतासां चैव दानेन शीघ्रं मुच्येत किल्बिषात् पश्चाच्युति पथं दिव्यं उत्कर्णेन च श्रावयेत् यावत् प्राणान् प्रमुञ्चेत कृत्वा कर्म सुदुष्करम् दृष्ट्वा सुविह्वलं ह्येनं मम मार्गानुसारिणं प्रयाणकाले तु नरो मन्त्रेण विधिपूर्वकम् मन्त्रेणानेन कर्तव्यं सर्वसंसारमोक्षणम् मधुपर्कं त्वरं गृह्य क्षेमं मन्त्रमुदाहरेत् मन्त्रः ॐ गृह्णीष्व मे सुविमलं मधुपर्कमाद्यं संसारनाशनकरं त्वमृतेन तुल्यम् नारायणेन रचितं भगवत्प्रियाणां दाहेत शान्तिकरणं सुरलोकपूज्यम् तत एतेन मन्त्रेण दद्याद्वै मधुपर्ककम् मृत्युकाले तु पुरुषो परलोकसुखावहम् एवं विनिसृते प्राणे संसारं जन गच्छति नष्टसंज्ञं समुद्दिश्य ज्ञात्वा मृत्युवशङ्गतम् महावनस्पतिं गत्वा गन्धांश विविधानति महावनस्पतिं गत्वा गन्धांश विविधानपि घृततैलसमायुक्तं कृत्वा वै देहशोधनम् तेजो व्ययकरं चास्य तत्सर्वं परिकल्प्य च दक्षिणायां शिरकृत्वा सलीले सन्निधाप्य च तीर्थाध्यावाह्नं कृत्वा स्नापनं तस्य कारयेत् गयादीनि च तीर्थानि ये च पुण्याशिलोच्चयाः कुरुक्षेत्रं च गंगा च यमुना च सरिद्वरा कौशिकी च पयोष्णी च सर्वपापप्रणाशिनी गण्डके भद्रनामा च सरयोर्बलधा तथा वनानि नववाराहे तीर्थे पिण्डारके तथा पृथिव्यां यानि तीर्थानि चत्वार सागरस्तथा सर्वाणि मनसाध्यात्वा स्नानमेवं तु कारयेत्
प्राणैर्हृतं तु तं ज्ञात्वा चितां कृत्वा विधानतः तस्य उपरि संस्थाप्य दक्षिणाग्रं शिरस्तथा दिव्यानग्नि मुखान् ध्यात्वा गृह्य हस्ते हुताशनम् प्रज्वाल्य विधिवत्तत्र मन्त्रमेत मुदाहरेत् कृत्वा सुदुष्करं कर्म जानता वाप्य जानता मृत्युकाल वशं प्राप्य नर पञ्चत्वमागतः धर्मा धर्म समायुक्तो लोभमोह समावृतः दह चैतस्य गात्राणि देवलोकं स गच्छतु एवमुक्त्वा ततः शीघ्रं कृत्वा चैव प्रदक्षिणां ज्वलमानं तदा वह्निं शिरस्थाने प्रदापयेत् चातुर्वर्ण्येषु संस्कारं एवं भवति पुत्रक गात्राणि वाससि चैव प्रक्षाल्य विनिवर्तयेत् मृतं नाम तथोद्दिश्य दद्यात् पिण्डं महीतले तदा प्रभृति च शौचं देवकर्म न कारयेत् इति श्रीवराहपुराणे भगवच्छास्त्रे श्राद्धोत्पत्ति निरूपणं नाम सप्ताशीत्यधिकशततमोऽध्यायः।